श्री सूर्यकवचम्। याज्ञवल्क्य उवाच। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवां सहस्रं किरणं स्तोत्रमेतु तदीर्यते। शिरो मे भास्करः पातु ललाटमेडमीतदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः। ध्राणं धर्मं ध्रुणिं पातु बन्धनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग् योधिते स्वस्थः मानसः। सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च वन्दितः। इति श्री याज्ञवल्क्य विरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवां सहस्रं किरणं स्तोत्रमेतु तदीर्यते। शिरो मे भास्करः पातु ललाटमेडमीतदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः। ध्राणं धर्मं ध्रुणिं पातु बन्धनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग् योधिते स्वस्थः मानसः। सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च वन्दितः। इति श्री याज्ञवल्क्य विरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवां सहस्रं किरणं स्तोत्रमेतु तदीर्यते। शिरो मे भास्करः पातु ललाटमेडमीतदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः। ध्राणं धर्मं ध्रुणिं पातु बन्धनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग् योधिते स्वस्थः मानसः। सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च वन्दितः। इति श्री याज्ञवल्क्य विरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं। धातवाङ्सहस्रं किरणं स्तोत्रमे तु तदीर्यते। शिरो मे भास्करः पातु ललाटमेडमीतदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः। ध्राणं धर्मं धृणिं पातु बन्धनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः। सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च वन्दितः। इति श्री याज्ञवल्क्यविरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं। शरीरारोग्यदिव्यं सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवाङ्सहस्रं किरणं स्तोत्रमे तु तदीर्यते। शिरो मे भास्करः पातु ललाटमेडमीतदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः। ध्राणं धर्मं धृणिं पातु बन्धनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः। सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च वन्दितः। इति श्री याज्ञवल्क्यविरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं। शरीरारोग्यदिव्यं सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवाङ्सहस्रं किरणं स्तोत्रमे तु तदीर्यते। शिरो मे भास्करः पातु ललाटमेडमीतदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः। ध्राणं धर्मं धृणिं पातु बन्धनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः। सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च वन्दितः। इति श्री याज्ञवल्क्यविरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं। शरीरारोग्यदिव्यं सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवाङ्सहस्रं किरणं स्तोत्रमे तु तदीर्यते। शिरो मे भास्करः पातु ललाटमेडमीतदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः। ध्राणं धर्मं धृणिं पातु बन्धनं वेदवाहनः। जिह्वां मे मानदः पातु। कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग् योधिते स्वस्थः मानसः सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च वन्दित। इति श्री याज्ञवल्क्य विरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवां सहस्रं किरणं स्तोत्रमेतदुदीर्यते। शिरो मे भास्करः पातु ललाटमेडमितदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः। घ्राणं धर्मं धृणिं पातु वन्दनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग् योधिते स्वस्थः मानसः सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च वन्दित। इति श्री याज्ञवल्क्य विरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवां सहस्रं किरणं स्तोत्रमेतदुदीर्यते। शिरो मे भास्करः पातु ललाटमेडमितदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः। घ्राणं धर्मं धृणिं पातु वन्दनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग् योधिते स्वस्थः मानसः सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च वन्दित। इति श्री याज्ञवल्क्य विरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवां सहस्रं किरणं स्तोत्रमेतदुदीर्यते। शिरो मे भास्करः पातु ललाटमेडमितदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः। घ्राणं धर्मं धृणिं पातु वन्दनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग् योधिते स्वस्थः मानसः सुरोगो मुक्तो दीर्घायु। सुखं पुष्टिं च बन्दित। इति श्री याज्ञवल्क्य विरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सब सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवां सहस्रं किरणं स्तोत्रमेतु तदीर्यते। शिरो मे भास्करः पातु ललाटमेडमीतदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः। ध्राणं धर्मं ध्रुणिं पातु बन्धनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च बन्दित। इति श्री याज्ञवल्क्य विरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सब सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवां सहस्रं किरणं स्तोत्रमेतु तदीर्यते। शिरो मे भास्करः पातु ललाटमेडमीतदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः। ध्राणं धर्मं ध्रुणिं पातु बन्धनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च बन्दित। इति श्री याज्ञवल्क्य विरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सब सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवां सहस्रं किरणं स्तोत्रमेतु तदीर्यते। शिरो मे भास्करः पातु ललाटमेडमीतदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः। ध्राणं धर्मं ध्रुणिं पातु बन्धनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च बन्दित। इति श्री याज्ञवल्क्य विरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सब सौभाग्यदायकम्। दैदीप्यमानमुकुटं। शतवाङ्सहस्रं किरणं स्तोत्रमेतु तदीर्यते। शिरो मे भास्करः पातु ललाटमेडमीतदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः। ध्राणं धर्मं धृणिं पातु बन्धनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग् योधिते स्वस्थः मानसः। सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च वन्दित। इति श्री याज्ञवल्क्य विरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं। शरीरारोग्यदिव्यं सग् सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवाङ्सहस्रं किरणं स्तोत्रमेतु तदीर्यते। शिरो मे भास्करः पातु ललाटमेडमीतदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः। ध्राणं धर्मं धृणिं पातु बन्धनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग् योधिते स्वस्थः मानसः। सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च वन्दित। इति श्री याज्ञवल्क्य विरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं। शरीरारोग्यदिव्यं सग् सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवाङ्सहस्रं किरणं स्तोत्रमेतु तदीर्यते। शिरो मे भास्करः पातु ललाटमेडमीतदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः। ध्राणं धर्मं धृणिं पातु बन्धनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग् योधिते स्वस्थः मानसः। सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च वन्दित। इति श्री याज्ञवल्क्य विरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं। शरीरारोग्यदिव्यं सग् सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवाङ्सहस्रं किरणं स्तोत्रमेतु तदीर्यते। शिरो मे भास्करः पातु ललाटमेडमीतदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः। ध्राणं धर्मं धृणिं पातु बन्धनं वेदवाहनः। जिह्वां मे मानदः पातु। कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग् योधिते स्वस्थः मानसः सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च वन्दितः। इति श्री याज्ञवल्क्य विरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवां सहस्रं किरणं स्तोत्रमेतदुदीर्यते। शिरो मे भास्करः पातु ललाटमेडमितदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः। घ्राणं धर्मं धृणिं पातु वन्दनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग् योधिते स्वस्थः मानसः सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च वन्दितः। इति श्री याज्ञवल्क्य विरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवां सहस्रं किरणं स्तोत्रमेतदुदीर्यते। शिरो मे भास्करः पातु ललाटमेडमितदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः। घ्राणं धर्मं धृणिं पातु वन्दनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग् योधिते स्वस्थः मानसः सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च वन्दितः। इति श्री याज्ञवल्क्य विरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवां सहस्रं किरणं स्तोत्रमेतदुदीर्यते। शिरो मे भास्करः पातु ललाटमेडमितदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः। घ्राणं धर्मं धृणिं पातु वन्दनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग् योधिते स्वस्थः मानसः सुरोगो मुक्तो दीर्घायु। सुखं पुष्टिं च वन्दित। इति श्री याज्ञवल्क्य विरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवां सहस्रं किरणं स्तोत्रमेतु तदीर्यते। शिरो मे भास्करः पातु ललाटमेडमीतदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः घ्राणं धर्मं धृणिं पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च वन्दित। इति श्री याज्ञवल्क्य विरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवां सहस्रं किरणं स्तोत्रमेतु तदीर्यते। शिरो मे भास्करः पातु ललाटमेडमीतदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः घ्राणं धर्मं धृणिं पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च वन्दित। इति श्री याज्ञवल्क्य विरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवां सहस्रं किरणं स्तोत्रमेतु तदीर्यते। शिरो मे भास्करः पातु ललाटमेडमीतदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः घ्राणं धर्मं धृणिं पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च वन्दित। इति श्री याज्ञवल्क्य विरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सौभाग्यदायकम्। दैदीप्यमानमुकुटं। मकरकुण्डलं ध्यातवां सहस्रं किरणं स्तोत्रमेतु तदीर्यते। शिरो मे भास्करः पातु ललाटमेडमीतदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः ध्राणं धर्मं ध्रुणिं पातु बन्धनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च वन्दित। इति श्री याज्ञवल्क्यविरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवां सहस्रं किरणं स्तोत्रमेतु तदीर्यते। शिरो मे भास्करः पातु ललाटमेडमीतदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः ध्राणं धर्मं ध्रुणिं पातु बन्धनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च वन्दित। इति श्री याज्ञवल्क्यविरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवां सहस्रं किरणं स्तोत्रमेतु तदीर्यते। शिरो मे भास्करः पातु ललाटमेडमीतदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः ध्राणं धर्मं ध्रुणिं पातु बन्धनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च वन्दित। इति श्री याज्ञवल्क्यविरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवां सहस्रं किरणं स्तोत्रमेतु तदीर्यते। शिरो मे भास्करः पातु ललाटमेडमीतदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः ध्राणं धर्मं ध्रुणिं पातु बन्धनं वेदवाहनः जिह्वां मे मानदः पातु। कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग् योधिते स्वस्थः मानसः सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च वन्दित। इति श्री याज्ञवल्क्यविरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवां सहस्रं किरणं स्तोत्रमेतदुदीर्यते। शिरो मे भास्करः पातु ललाटमेरमितदूति नेत्रे दन्मणि पातु श्रवणे वाशीश्वरः। घ्राणं धर्मं धृणिं पातु वन्दनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग् योधिते स्वस्थः मानसः सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च वन्दित। इति श्री याज्ञवल्क्यविरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवां सहस्रं किरणं स्तोत्रमेतदुदीर्यते। शिरो मे भास्करः पातु ललाटमेरमितदूति नेत्रे दन्मणि पातु श्रवणे वाशीश्वरः। घ्राणं धर्मं धृणिं पातु वन्दनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग् योधिते स्वस्थः मानसः सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च वन्दित। इति श्री याज्ञवल्क्यविरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवां सहस्रं किरणं स्तोत्रमेतदुदीर्यते। शिरो मे भास्करः पातु ललाटमेरमितदूति नेत्रे दन्मणि पातु श्रवणे वाशीश्वरः। घ्राणं धर्मं धृणिं पातु वन्दनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग् योधिते स्वस्थः मानसः सुरोगो मुक्तो दीर्घायु। सुखं पुष्टिं च बन्दित। इति श्री याज्ञवल्क्य विरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सब सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवां सहस्रं किरणं स्तोत्रमेतु तदीर्यते। शिरो मे भास्करः पातु ललाटमेडमीतदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः। ध्राणं धर्मं ध्रुणिं पातु बन्धनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च बन्दित। इति श्री याज्ञवल्क्य विरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सब सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवां सहस्रं किरणं स्तोत्रमेतु तदीर्यते। शिरो मे भास्करः पातु ललाटमेडमीतदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः। ध्राणं धर्मं ध्रुणिं पातु बन्धनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च बन्दित। इति श्री याज्ञवल्क्य विरचितं श्रीसूर्यकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूलः सूर्यस्य कवचं शुभं शरीरारोग्यदिव्यं सब सौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यातवां सहस्रं किरणं स्तोत्रमेतु तदीर्यते। शिरो मे भास्करः पातु ललाटमेडमीतदूति नेत्रे दन्मणि पातु श्रवणे वाशेश्वरः। ध्राणं धर्मं ध्रुणिं पातु बन्धनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य विषगाः सर्वसिद्धया। शुष्णातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सुरोगो मुक्तो दीर्घायु सुखं पुष्टिं च बन्दित।